अस्तु मन्यः कुर्मः। यस्य ज्ञानदया सिन्धोरगाधस्य नघामनः सेव्यतामक्षयो धीराः सश्रियेजामृताय च। नमः सर्वेभ्यः बहुभ्यः श्रोतृभ्यः मान्यः। अस्माभिः गते पाठे पठितं तत् एकवारं स्मरामः। वयम् अमरकोशः इत्याख्यस्य ग्रन्थस्य प्रथमकाण्डस्य प्रथमं स्वर्गवर्गं पठन्तः स्मः। अस्य स्वर्गवर्गस्य अस्माकं क्रमे पञ्चषष्टितमः पाठः गतपाठः प्रवृत्तः। षट्षष्टितमः च श्लोकः। तत्र नवनिरन्तरस्य नामसु नित्यावन नित्य अनवरत अजस्र इति नामत्रयं पठितम्। नित्यानवरताजस्रमपि इति नाम नित्यम् अनवरतम् अजस्रम् इति। तदनन्तरम् अतिशयस्य चतुर्दश नाम्नां पठनमारब्धं। तत्र अतिशयो भरः, अतिवेलः, भृशम्, अत्यर्थः, अत्यर्थम्, अतिमात्रम्, उद्गाढं, निर्भरम् इति इमानि नामानि अतिशयस्य पठितानि। कानिचन अवशिष्टानि यानि सन्ति तानि नामानि इदानीम् अद्य पठनीयानि वर्तन्ते अतिशयस्य। एवञ्च षट्षष्टितमः पाठः अस्माकं क्रमे आरब्धः भवति। सप्तषष्टितमं च पद्यम् अद्य वयं पठामः। फलकं दर्शये। स्यादिति चिन्तयामि। तीव्रैकान्तनितान्तानि गाढगाढ दृढानि च इमानि पठनीयानि सन्ति। तीव्रैकान्त तीव्र इत्यतः पश्यामः। एकक्षणं। तत्र तीवति इति कथयति पश्यन्तु। तीवति तीवस्थौल्ये दन्त्योष्ठ्यान्तः नाम वकारान्तः, वकारस्य दन्तोष्ठम् तीव इति धातुः बाहुलकाद् रक् नाम अणादिसूत्रेण अणादयो बहुलम् इति प्रवृत्या रक् प्रत्ययः अस्मात् धातोः अपि भवति। अतः तत्र तीव रकः क कित् भवति। तीव्र इति सिद्धं भवति अतिशयस्य नामान्तरम्। ततः बाहुलात् इत्युक्ते किम् अस्ति महोदय? बाहुल्यं वा? आम् अणादिसूत्राणि यानि सन्ति तानि पश्यामः चेत् साक्षात् तीव धातोः रक् न दृश्यते। अन्येभ्यः धातुभ्यः एव रक् दृश्यते रक् विधायकैः सूत्रैः। तथापि अन्यत्रापि रक् दृश्यते खलु। तीव्र इत्यत्र रकः अपेक्षा अस्ति। अतः एव तत्र सूत्रकारेण उणादीनां नाम भगवता पाणिनिना उणादीनाम् अष्टाध्याय्यां पृथक्तया निवेशः न कृतः। एकेनैव सूत्रेण एतेषां विषये उक्तं किम् उणादयो बहुलम्। उणादयः बहुलं प्रवर्तन्ते, परन्तु उणादयः केचन प्रत्ययाः सन्ति। ते शाकटायनविरचिताः प्रत्ययाः। ते प्राक्तन ऋषीणां ते प्रत्ययाः यथावत् सूत्रकारेण गृहीताः, परन्तु अ, ते बहुलं प्रवर्तन्ते। बहुलं चेत्यस्य अर्थं वयं जानीमः। क्वचित् प्रवृत्तिः, क्वचित् प्रवृत्तिः, क्वचित् विभाषा, क्वचिदन्यदेव इति चत्वारः अर्थाः। अतः यत्र प्रवृत्तिः नास्ति अथवा साक्षात् विधानं नोक्तं तत्रापि शिष्टप्रयोगसामर्थ्यात् प्रवर्तते। अतः बाहुलकात् नाम उणादयो बहुलमित्यत्र बहुलग्रहणसामर्थ्यात्
रकः विधानं भवति इति भावः। महोदय सम्यक्। महोदय अत्र रक् इति कित् अस्ति महोदय। कित् आमाम्। इति किञ्चित् प्रयोजनम् अस्ति अत्र। अत्र तु नापि स्यात् यतोहि लघुपदाः लघुपदगुणस्य अत्र प्रवृत्तिः नास्ति यतः तीव धातुः ईकारः दीर्घः अस्ति। आम् आम् अन्यत्र अन्यत्र भवितुमर्हति। अस्तु। अपि च आम् तदपि द्रष्टव्यम्। आ, यथा चितः इति स्वरे प्रयोजनं वदति खलु सूत्रम्। एवमेव तत्र कितः अपि कितः एकं सूत्रम् अस्ति महोदय कितः प्रकरणे। इत्यपि स्वरे प्रयोजनमस्ति तत्र षष्ठाध्याये। तत्र परन्तु तद्धितविषये अस्ति। तद्धितस्य कितः अन्तः उदात्तः भवतु। उणादयः तु न तद्धिताः। एते कृदन्ताः सन्ति। उणादिप्रत्ययाः सर्वेपि कृतुसंज्ञकाः सन्ति। यतोहि कृत्सु कृतां मध्ये सूत्रकारेण उणादयो बहुलमिति पठितं वर्तते। धातोः विधीयन्ते यते अतः एतेपि कृतः एव इति भावः। अतः अत्र कित्करणस्य तथा फलं नास्ति इति भाति। अस्तु ततः महोदय क्षम्यतां, आ, तत्र दन्तोष्ट्यान्तः इति किमर्थम् उक्तं? तत्र नाम किमपि भ्रमेण विषय? तीब हा। इति बकारान्तं नावगच्छेयुः अत्र ओ पश्य। एवं वा, वकारः दन्तुष्टः अस्ति अस्ति बकारस्य दन्तोष्ठम्। अस्तु अस्तु, एवं वा। बकारस्य तु केवलम् ओष्ठमेव। हम्म। अतः दन्त्योष्टं। स्पष्टतायै उक्तं नाम तीव इति बकारान्तः धातुः अस्ति एषः। ओ अस्तु अस्तु, आ, धन्यवादः। आ, आ। ततः अग्रिमः शब्दः कः अस्ति? आ, एकान्त एकान्तं नितान्तं। किं कथयति एकान्तविषये? हा, पश्यतु। एको अन्तः निश्चयः अत्र इति इति अ, एकः अन्तः यस्मिन् इति बहुव्रीहि ग्राह्यः वस्तुतः। एकः अन्तः अत्र अत्र नाम अस्मिन् इति भावः। तथा रीत्या संगतिः करणीया। तर्हि अन्तशब्दः निश्चयार्थे अपि अस्ति एव खलु। अतः बहुव्रीहिः अत्र इति चिन्तयामि। सम्यक् अस्तु। इति अस्ति। तर्हि तावदेव। तर्हि सः कः निश्चयः इति प्रश्नः जायते नाम कस्य पर्यायं वयम् एतं पठन्तः स्मः। एतं वयम् अतिशयस्य पर्यायशब्दत्वेन पठन्तः स्मः। अतः नाम अत्र न्यूनता नास्ति आधिक्यमेव अस्ति अतिशय्यता एव वर्तते। एतादृशः निश्चयः भवति यस्मिन् कर्मविशेषे अथवा क्रियायां तत्र वयम् एकान्तः एकान्तम् इति प्रयुञ्ज्महे। अतिशयस्य एकं नाम एकान्तम् इत्यपि भवति। परन्तु एकान्तम् इति तु अतिशयार्थे कथं भवति? भिन्नार्थेऽपि अस्ति। भिन्नार्थे अपि अस्ति। रहसि हम्म। यत्र शब्दः न भवेत् अन्ये न भवेयुः एकः शान्तिः भवेत्। सत्यम्, एकः अन्तः यस्मिन् सः इति भवति वा? आ, तदेव अस्तु परन्तु अत्र अन्तशब्दः निश्चयार्थः अस्ति अस्तु अस्तु। एवं रीत्या। परन्तु एतद् अतिशयनामसु अपि पठ्यते अन्ये अर्थे अपि स्यात्। अत्र अतिशयनामसु अपि अस्ति एकान्तशब्दः। तथा अस्ति। अग्रिममस्ति नितान्तम्। नितान्तं निताम्यति स्म। तर्हि अत्र नि उपसर्गपूर्वकात् तं धातुः काङ्क्षार्थः अकर्मकत्वात् कर्तृक्तः गत्यर्थः कर्मकश्लिशशीन् इत्यादि सूत्रमस्ति खलु। अतः
कर्तृर्थे तत् स्वीकृतः वर्तते अनुनासिकस्य विच्छलोकमिति इति सूत्रेण दीर्घः नाम तं धातौ तकारोत्तरवर्ती अकारः सः दीर्घत्वं भजते अतः नि ताम त मकारस्य पश्चापदान्तस्य झलित्यनेन अनुस्वारः परसवर्णत्वेन नकारः एव लभ्यते नितान् त नितान्त विभक्तिकार्यं कृत्वा नितान्तम् इति सिद्ध्यति सम्यक् मन्यः महोदय अत्र निताम्यति इति को अर्थः नि उपसर्गेण सह तम धातुं आम् योजयित्वा आम् तम धातुः वस्तुतः काङ्क्षार्थकः परन्तु नि उपसर्गपूर्वकेण नि उपसर्गपूर्वकः तम धातुः प्रयुक्तश्चेत् तर्हि सः अतिशयक्रियां द्योतयेत् उपसर्गबलात् अर्थभेदः अतिशयार्थे वयम् अत्र पठन्तः स्मः खलु मान्यानाम् एवं समन्वयनं करणीयं महोदय अस्तु एवम् ततः आ, अत्र अग्रिमं नाम भवति गाढं तद्विषये कथयति पश्यन्तु आ, गाढम् उद्गाढवत् अस्माभिः पूर्वं तत्र अतिवेलभृशात्यर्थातिमात्रोद्गाढनिर्भरं निर्भरं तत्र निउसर्गपूर्वक न उदुपसर्गपूर्वक गाः धातोः क्तान्तम् उद्गाढमिति साधितमासीत् खलु तद्वदेव अत्रापि प्रक्रिया अस्ति भेदः एषः यत् उपसर्गः नास्ति तावदेव अतः उद्गाढशब्दोऽपि अतिशयार्थे अस्ति गाढशब्दोऽपि अतिशयार्थे अस्ति हम्म? अहं गाढं योगाभ्यासम् इच्छामि गाढम् ईश्वरम् इच्छामि नाम अतिशयेन अथवा अतिशयत्वेन इच्छामि इति भावः प्रान्तीयभाषायामपि अस्ति महोदय घाडा इति शब्दः तेलुगुभाषायाम् अस्ति आम् घाडमिच्छामि गाढ आमाम् गाढप्रेम अस्ति इति यत्र आमाम् तद् हिन्द्यामपि अस्ति प्रगाढ गाढ आमाम् अस्तु अस्तु अपि च वस्तुतः अन्यत्रापि अस्ति खड़ी बोली मध्ये अपि अस्ति कि इस कपड़े को गाढ़ा रंग चढ़ गया है गाढ़ा इत्यपि वदन्ति तत्र वस्तुतः अतिशयार्थ एव अस्ति भिन्नार्थः नास्ति अत्र सर्वं नपुंसकलिङ्गे अस्ति महोदय। आमामामाम् आम् तद् ज्ञायते गाढबाढ दृढानि च इति प्रयुक्तं खलु समाहारद्वन्द्वे नपुंसकता प्रयुक्ता अतः नपुंसकलिङ्गे एकान्तः इति अस्ति खलु एकान्तम् इति अतिशयार्थे वा? अतिशयार्थे नपुंसकलिङ्गे अस्तु। ततः बाढ इति अस्ति तत्र धातुं आम् आं वदन्तु क्षम्यतां वदन्तु क्षम्यतां क्षम्यतां महोदय आम् तत्र धातु किमस्ति गाः आ, गाः विलोड गाहु विलोडन इति आसीत् विलोडने इत्युक्ते किमस्ति महोदय विलोडनं नाम तस्य मज्जिगे when you आम् आम् beat curd and make यत् buttermilk, चषके that is किमपि vilodana. चषके टु किमपि स्टिरिङ्ग् अत एवं करोमि वा तत्र आम् एतत् चमसेन वयं ओ अस्तु किमपि मधुरं संस्थाप्य मिश्रीकुर्मः हस्तेन अस्तु अस्तु तद् विलोडने आलोडनं विलोडनं अथवा पुरा मिक्सिङ्ग् इति अर्थे अस्ति वा हा वक्तुं शक्यते पुराकाले तत्र दधिपूरिते घटे दण्डविशेषं मन्थनं मथ्नाति मन्थनं कुर्मः स्म रज्ज्वा ओ कर्षणं अस्ति कृत्वा तदपि एवं वा अस्तु आलोडनं अस्तु विलोडनम् एवं भवति अस्तु अस्तु धन्यवादः अत्र सः एव अर्थः इति न भिन्नार्थः अपि भवितुमर्हति अतिशयार्थः अत्र स्वीक्रियते तावत् धातूनाम् अनेकार्थत्वं प्रसिद्धमस्ति प्रयोगानुसारेण तथा बाहृ प्रयत्ने इति कथयति एषः तर्हि हृदित् अस्ति धातुः ऋकारस्य इति संज्ञा बाह हकारान्तता लभ्यते कथयति क्षुब्धस्वान्तध्वान्त इति निपातितं नाम अस्मिन् सूत्रे निपात्यते एषः शब्दः निपातनं सिद्धप्रक्रियस्य निर्देशः निपातनं भवति नाम पृथक्तया अस्य प्रकृतिप्रत्ययविचारः करणीयः इति नास्ति विशेषेण अस्मिन् क्षुब्धस्वान्तध्वान्त इत्यादि सूत्रे एव एषः बाढशब्दः निपातितः अस्ति इति
बाढं भृशप्रतिज्ञयोः भृशार्थे प्रतिज्ञार्थे च बाढशब्दः प्रयुक्तः वर्तते इति। महोदय अत्र प्रतिज्ञो इति को अर्थः? प्रतिज्ञयोः प्रतिज्ञयोः नाम प्रतिज्ञां प्रतिज्ञां कुर्मः खलु इदानीं यथा केनचन मम कृते प्रार्थितम् अथवा आदिष्टः अथवा किमपि अस्तु इतः परं व्याकरणाध्ययनं सम्यक् करोतु इति आचार्यः वदेत्। तर्हि अहं तत्र तत्र मदीयां प्रतिज्ञाम् एतेन शब्देन ज्ञापयितुं शक्नोमि। बाढमाचार्य नाम आचार्य निश्चयेन अहं करिष्यामि, मम तत्र प्रतिज्ञा अस्ति। अद्य सायंकाले मम गृहे सत्यनारायणकथा अस्ति, अतः अवश्यम् आगच्छतु भवान् पुरोहितमहोदय, भवन्तं विना कार्यं न सेत्स्यति। बाढं यजमान आगमिष्यामि। तर्हि पुरोहितः आगतः, किं खादिष्यति पुरोहितमहोदय? अहं तु मधुरं बाढम् इच्छामि, नाम अतिशयेन इच्छामि। एवं भिन्नभिन्नप्रसङ्गे प्रतिज्ञार्थो वा वर्षार्थो वा गृहीतुं शक्यते महोदय। अस्तु। हा। दृढशब्दः अस्ति, दृह द्रिहि वृद्धौ धातुद्वयमस्ति, दृह धातुः द्रिहि वृद्धौ इति धातु। अयमपि निपात्यते दृढस्थूलवलयोः इत्यनेन सूत्रेण दृढशब्दः क्तान्तः निपात्यते, निपातनेनैव एतदपि सिद्धं भवति। सिद्धप्रक्रियस्य निर्देशः निपातनं। दृढस्थूले भृशे शक्ते च अन्यस्मिन् कोशे अस्य स्थूलार्थः अपि अस्ति। भृशार्थ नाम अतिशयार्थोऽपि अस्ति, शक्तार्थोऽपि अस्ति। एवं 14 नामानि इमानि तत्र अतिशयस्य भवन्ति मान्याः। मन्ये भवतां स्पष्टानि स्युः इति भाति। महोदय तत्र दृढा इति धातुः कः अस्ति? दृह् इति अस्ति न? दृह् तस्य दृह् दृह् धातु। दृह् धातु अर्थः भिन्नः अस्ति, अन्यः अर्थः वृद्धौ वृद्ध्यर्थकः अस्ति। वृद्ध्यर्थकः अस्ति। अस्तु। होढः इति सूत्रमस्ति खलु महोदय, किमर्थं निपातनम्? अर्थे स्थूलबलार्थे साक्षात् पठितः एषः शब्दः, दृढशब्दः। अत्र महोदय धातुद्वयं सेट् अस्ति महोदय, अतः तदपि इट् कारणं भवितुमर्हति, इटः अभावाय। इट् अभावः, अतः निपातनं। पुनश्च महोदय अर्थविशिष्ट अस्ति। आम्, दृढ अर्थविशेष कारणद्वयमस्ति, हाँ, अर्थविशेष स्थूलार्थः बलार्थः। हाँ। इटः च वारणाय अपि निपातनं भवति। अस्तु अस्तु। एवमस्ति। इदानीम् एतेषां शब्दानां विषये कथयति इतोपि विशेषम्। क्लीबे शीघ्राद्यसत्वे स्यात्, त्रिषु येषां सत्त्वगामी यत् इति। हम्म। पश्यन्तु, अस्माभिः किञ्चित् पृष्ठे गन्तव्यं भविष्यति कोशे। पश्यन्तु, अत्र शीघ्रादयः केचन शब्दाः अस्माभिः पठिताः। अत्र पश्यन्तु, अथ शीघ्रं त्वरितं लघुक्षिप्रमपरं द्रुतं सत्वरं च परं तूर्णम् आशु च सततम् अनारतम् इत्यादिकं। तथा अतिशयनामानि कानिचन पठितानि, अतिशयो भरः। तर्हि किं कथयति अत्र? लिङ्गनिर्देशं कुर्वन् अस्ति, विशिष्टे अर्थे गम्यमाने। क्लीबे शीघ्राद्यसत्वे स्यात् त्रिषु येषां सत्त्वगामी यत्। क्लीबे नपुंसकलिङ्गे शीघ्रादि शीघ्रादि यत् यत् शब्दरूपं वयं पूर्वं पठितवन्तः, तत् शीघ्रातिशब्दरूपं क्लीबे भवति, परन्तु असत्त्वार्थे गम्यमाने। सत्त्वं द्रव्यं, न सत्त्वम् असत्त्वम्, अविद्यमानं सत्त्वं यस्य तत् असत्त्वम् इति वा वक्तुं शक्यते।
द्रव्यं नाम किम्? तदेव कारक लिंगादि रहितं चादयो सत्त्व इत्यत्र उच्यते खलु अष्टाध्याय्याम् तत्सत्त्वम् असत्त्वम् अत्र अवगन्तव्यं तद् व्याख्याता कथयति शीघ्रादिदृढपर्यन्तं शीघ्र इति शब्दादारभ्य दृढपर्यन्ताः एते ये शब्दाः अस्माभिः पठिताः अधुनैव गतासु च कक्षासु क्रियाविशेषणत्वात् अद्रव्ये वर्तमानं क्लीबे स्यात् नाम क्रियाविशेषणत्वेन एते यदा प्रयुज्यन्ते तर्हि एतेषां नपुंसकलिङ्गता भवति तं शीघ्रं खादामि तत्र क्रियाविशेषणत्वेन एते प्रयुज्यन्ते उदाहरणानि च ददाति शीघ्रं जुहोति क्रियाविशेषणत्वं सततं भुङ्क्ते येषां मध्ये यत् सत्त्वगामी श्लोकस्य अर्थं बोधयन्नस्ति एतत् तु असत्त्वार्थे परन्तु सत्त्वगामी द्रव्यगामी तत् सत्त्वगामी इस् इक्वल् टु द्रव्यगामी मया उक्तं खलु सत्त्वं नाम द्रव्य सत्त्वगामी द्रव्यगामी तत् सत्त्वं गच्छति इति सत्त्वगामी अथवा द्रव्यं गच्छति इति द्रव्यगामी नाम सत्त्वार्थे प्रयुज्यते यत् तत् इति विवक्षा लिङ्गसङ्ख्याकारकान्वितत्वं द्रव्यत्वं तन्नास्ति यत्र तद् अद्रव्यत्वं तदेव सत्त्वम् असत्त्वम् इति नामभ्याम् अपि उच्यते तर्हि यत्र लिङ्गसङ्ख्याकारकान्वितत्वम् अस्ति एते एव एतेषां तथा विवक्षा अस्ति तदा एते शीघ्रादयः त्रिषु वाच्यलिङ्गम् इत्यर्थः नाम एतेषां विशेष्यनिघ्नता भवति विशेष्यस्य यल्लिङ्गं तदेव एतेषामपि लिङ्गं भवति यथा जरा शीघ्रः जरा शीघ्रः मृत्युः शीघ्रं वयः इत्यादि एवं रीत्या अवगन्तव्यमिति भावः क्रियाविशेषणत्वेन नपुंसकता कस्यचित् विशेष्यस्य विशेषणत्वेन प्रयुज्यन्ते तदा विशेष्यानुसारं लिङ्गं तावदेव अतिशय भरयोः अतिशयशब्दः भरशब्दः च असत्त्ववचन असत्त्ववचनत्वेपि पुंस्त्वमेव पुल्लिङ्गेन निर्देशात् नाम अमरकोशे विशेषेण अनयोः पुल्लिङ्गतया निर्देशः कृतः अस्ति अतः असत्त्ववचनं वा भवतु तदापि एते अतिशयशब्दः भरशब्दः च पुल्लिङ्गे एव प्रयोक्ष्यते एतेषां नपुंसकलिङ्गे प्रयोगः न भविष्यति क्रियाविशेषणत्वेन वा प्रयुज्यताम् अथवा सत्त्ववाचकत्वेन वा प्रयुज्यताम् गाढैकान्तनितान्तानि पुमानतिशयो भरः इति रभसाच्च नाम रभसकोशे अपि गाढादीनां तत्र नपुंसकता उक्ता पुमान् अतिशयः भरः अतिशयशब्दः भरशब्दः तु पुल्लिङ्गे एव भवति सत्त्वं वा असत्त्वं वा कस्याञ्चिदपि स्थितम् अतिशयं पचति इति प्रयोगस्तु क्रियाविशेषणत्वात् कर्मत्वेन द्वितीयया क्रियाविशेषणत्वेन चेत् तर्हि तु द्वितीया एव भवति क्रियाविशेषणत्वेन अपि एते प्रयुज्यन्ते एतद्द्वयं प्रयुज्यते किम् अतिशय भर इति तर्हि क्रियाविशेषणत्वं भिन्नम् असत्त्वं भिन्नम् इत्यपि अवगन्तव्यम् परन्तु उपरि किम् उक्तम् अत्र पश्यन्तु दीर्घादिदृढपर्यन्तं क्रियाविशेषणत्वात् अद्रव्ये वर्तमानं क्लीबे स्यात् क्रियाविशेषणत्वात् अद्रव्यत्वं भवति तदा क्लीबे अस्ति परन्तु अधः किं वदति पुल्लिङ्गनिर्देशेन निर्देशन किम् अत्र पश्यन्तु अतिशयभरयोः असत्त्ववचनत्वेपि पुंस्त्वम् इति उक्तवान् खलु तदनन्तरं पुनः किम् उक्तवान् कश्चन प्रयोगः दृश्यते तत्र अतिशयं पचति इति प्रयोगस्तु क्रियाविशेषणत्वात् कर्मत्वेन द्वितीयः तर्हि एतत् हा सम्यक् सम्यक् एव वदति तत्र पुल्लिङ्गता एव अस्ति परन्तु क्रिया
विशेषणानां कर्मत्वं भवति इति सिद्धान्तः अस्ति। कौमुद्यादिषु तज्ज्ञायते। क्रियाविशेषणानां कर्मत्वं भवति। कर्मणि तस्मिन् अनुक्ते कर्मणि द्वितीया भवति। एतेन एतन्न शङ्कनीयं यत् अतिशयशब्दः अत्र नपुंसकलिङ्गे अस्ति। न न न, पुल्लिङ्गे एव अस्ति, परन्तु कर्मणि द्वितीया सा। क्रियाविशेषणानां च कर्मसंज्ञा भवति दीक्षितमते। कर्तृत्वं भवति नागेशमते। अस्तु, सः प्रौढग्रन्थविवादः सद्यः यत् दीक्षितमहोदयस्य एव पुत्रः एषः व्याख्याता। अतः दीक्षितमतं स्वीकृत्य पश्यामः। अतः अतिशयं पचति इत्यत्र कर्म कर्मणि द्वितीया एषा अस्ति। क्लीबता तु न कथयति च, नाम नपुंसकलिङ्गता न कथनीया अत्र। किमर्थं? नियतलिङ्गत्वात् कोशे एतेषाम् अतिशयशब्दस्य भरशब्दस्य च नित्यपुल्लिङ्गता उक्ता वर्तते, अतः कारणात्। हा, स्पष्टं मान्यः? महोदय, तत्र विषयद्वयमस्ति किल। एकः विषयः अस्ति क्रियाविशेषणं, द्वितीयम् अस्ति पुंसत्वम्। अत्र तु अतिशयः इति शब्दः अपि श्रूयते किल, पुल्लिङ्गे अपि श्रूयते अतिशयं। परन्तु तत्र यदि क्रियाविशेषणम् अस्ति तर्हि सर्वदा नपुंसकलिङ्गे भवति इति तु अस्ति किल। हा, तर्हि पुंस् क्रियाविशेषणानां नपुंसकलिङ्गताम् एषः न स्वीकरोति। भट्टोजिदीक्षितः तदनुयायिनश्च ते क्रियाविशेषणानां कर्मत्वं स्वीकुर्वन्ति। हा, क्रियाविशेषणशब्दः यः अस्ति सः स्वभावतः नपुंसकलिङ्गे अस्ति चेत् तस्य नपुंसकलिङ्गता ग्राह्या। यथा शीघ्रशब्दः नपुंसकलिङ्गे अस्ति तर्हि नपुंसकता गृह्यते क्रियाविशेषणकोटौ अपि। सम्यक्। यदि तत् क्रियाविशेषणं पुल्लिङ्गे अस्ति, इदानीं क्रियाविशेषणं यदि मूलतः नपुंसकलिङ्गे अस्ति, यथा शीघ्रं जुहोति, तर्हि शीघ्रशब्दः नपुंसकलिङ्गे अस्ति, परन्तु नपुंसकलिङ्गे सन् सः शब्दः कर्म अपि अस्ति। कर्मत्वात् तत्र द्वितीया अस्ति शीघ्रं जुहोति इत्यत्र। यतोहि नपुंसकलिङ्गशब्दानां द्वितीया न भवति इति नास्ति खलु, द्वितीया विभक्ति तु तेषामपि अस्ति। एवमेव अतिशयं पचति इत्यत्र अतिशयमिति नपुंसकलिङ्गे नास्ति, अस्ति तत् पुल्लिङ्गे एव, क्रियाविशेषणमेव, परन्तु पुल्लिङ्गे क्रियाविशेषणं यद् भवति तस्य कर्मसंज्ञा भवति। सिद्धान्तः अस्ति एषः। कर्मणि द्वितीया अस्ति एषा अतिशयं पचति। शीघ्रं जुहोति इत्यत्रापि कर्मणि द्वितीया एव शीघ्रं जुहोति। सततं भुङ्क्ते इत्यत्रापि सततम् इति कर्मणि द्वितीया एव अस्ति, परन्तु नाम कर्मपदं यदस्ति अथवा कर्मशब्दः यः सः अस्ति शीघ्रसतत, तद् नपुंसकलिङ्गे अस्ति मूलतः। अतिशयं पचति, भरं पचति इत्यादिषु सः पुल्लिङ्गे अस्ति। पुल्लिङ्गत्वात् तस्य द्वितीया एकवचने तत्र द्वितीया अस्ति इति भावः। परन्तु तत्र क्रियाविशेषणानां सर्वदा नपुंसकलिङ्गत्वं भवति, द्वितीयान्तं भवति इति तु एकं सूत्रमस्ति न महोदय। तत्र अष्टाध्याय्यां तत्र क्रियाविशेषणानां वार्तिकं नित्यत्वं किमपि पठितं मया न वार्तिकं स्मरामि। एवं वा? अस्तु। परन्तु क्रियाविशेषणानां नपुंसकता दीक्षितमते नास्ति। तन्मते तु अस्ति क्रियाविशेषणानां कर्मत्वं। कर्मत्वं तु स्वीकुर्मः, द्वितीयान्तं यथा सर्वदा क्रियाविशेषणानां द्वितीयान्तं भवति इति अपि अस्ति वा तत्र? किमिति क्रियाविशेषणानां द्वितीयान्तं भवेत् इति द्वितीयान्तं न, द्वितीया कथमायाति तत्र? कर्मणि कर्मत्वम्। ओके, अस्तु। अनुक्तत्वात् कर्मणि द्वितीया भवति। तादृशमेव अग्रेपि किमपि कथयति पश्यन्तु। शीघ्रादीनाम् अनियतलिङ्गानां हि क्रियाविशेषणत्वे क्लीबता। नाम क्रियाविशेषणत्वेन शीघ्रादीनां क्लीबता नपुंसकलिङ्गता वर्तते। अग्रे किं कथयति? न तु नियतलिङ्गानां तु तत्र क्लीबता नास्ति। क्वचित् भेद्यगामी इति पाठः
तस्य विशेष्यगामी इत्यर्थः। नाम अत्र सत्त्वगामी इति स्थाने कोशस्य कश्चन पाठः भिन्नः अपि दृश्यते, भेद्यगामी इति। तर्हि भेद्यं नाम विशेष्यगामी, नाम विशेष्यानुसारं तस्य लिङ्गं भवति। यदा वाचकः एते भवन्ति तदा। अपि च क्रियाविशेषणानां कर्तृत्वं वा कर्मत्वं वा क्लीबता वा अथवा यथा शब्दलिङ्गं मूलतः ग्राह्यं वा, अत्र विचाराः सन्ति, प्रौढाः विचाराः अपि सन्ति। नागेशदीक्षितयोः अत्र क्लेश अपि अस्ति। तद् शेखरादिषु स्पष्टीक्रियते, कौमुद्यां तस्य आधारः निर्मीयते। कौमुदीकक्षायां तु भवत्सु केचन सन्ति एव, तत्र अग्रे एषः विचारः आगच्छति, सूक्ष्मतया आगमिष्यति। एवं रीत्या विवेकः करणीयः भवति मन्ये। तर्हि अद्यतनपाठं इत्युक्ते महोदय आम्, इत्युक्ते महोदय आम्, यत्र कश्चन शब्द क्रियाविशेषणत्वेन प्रयुक्तः महोदय, किम् इति तद्वितीयः भवतः प्रयोगः। शब्दविच्छेदः जातः महोदय, पुनः वदतु। महोदय यत्र कश्चन शब्द क्रियाविशेषणत्वेन प्रयुज्यते तत्र अ, सः शब्दः कर्मत्वं निर्दिश्यते, अतः द्वितीयः प्रयोगः। आम् आम् आम्, क्रियाविशेषणानां कर्मत्वं भवति। इत्युक्ते महोदय यत्र यत्र क्रियाविशेषण अस्ति तत्र तत्र द्वितीया विभक्ति प्रयोगः अस्ति। आम्, अनुक्तकर्मणि द्वितीयायाः विधानत्वात्। तो इत्युक्ते महोदय क्रियाविशेषण किम अर्थम कर्म कारकम निर्दिश्यते। न, तथा यानि कर्मलक्षणानि तत्र भवता पठितानि खलु, अष्टाध्याय्यां पठ्यन्ते, तानि कर्मलक्षणानि अत्र न सङ्गच्छन्ते। यत् शीघ्रं अस्तु जुहोति, अत्र क्रियाविशेषणानां भिन्नतया कर्मसंज्ञा कृता अस्ति। नाम एतत् कर्म किम्, अस्य कर्मणः तर्हि अर्थः कः? इदानीं कर्तुः ईप्सिततमं कर्म भवति इति तत्र वदामः वयं। तर्हि अस्य कर्मणः अर्थः कः? क्रियाविशेषणं, क्रिया, तावदेव इति अर्थः। अस्तु अस्तु। एवं विवेकः करणीयः। तत्र सूत्रम् अस्ति न महोदय, स नपुंसकम् इति सूत्रम् अस्ति किल? तत्र अस्ति वा? हा, तत्र बालमनोरमायाम् एकवारं पश्यति एव महोदय, तत्र लिखितं स नपुंसकम्। सनपुंसकम्। बालमनोरमायां मृदु इति मृदु आ, पचति। स- हा, मृदु पश्यति, अधोभागे अस्ति महोदय, चतुर्थं वाक्यम् अधोभागतः, हा मृदु पश्यति, तस्मात् उपरि, हा मृदु पश्यति इति। मृदु पचति, क्रियाविशेषणमिदं द्वितीयान्तम् तर्हि तत्र क्रियाविशेषणं सर्वदा नपुंसकलिङ्गे एव भवति इति नास्ति वा? इति नास्ति। अस्तु। हम्म। किन्तु दीक्षित द्वितीया दीक्षितं द्वितीयान्तम् मते नास्ति। क्रियाविशेषणानां कर्मत्वात् द्वितीया इति उच्यते। कर्मत्वात् द्वितीया इति उच्यते। अस्तु हम्म। अस्तु। अपि च केषाञ्चन मते क्लीबता अस्ति इति स्मरामि, तद् द्रष्टव्यं, तद् कौमुद्यां यदा पठिष्यामः तदा क्रमेण आगमिष्यति। क्रियाविशेषण, हा अत्र पश्य अस्ति, क्रियाविशेषणानां द्वितीयैकवचनं क्लीबतेष्यते। तदेव कुत्रापि पठितं मया। अस्तु। अविभावश्च आम् इत्यत्र आम्। भाष्ये वा सिद्धान्तकौमुद्यां तु नास्ति प्रायः। अव्ययं नास्ति क्लीबता अस्ति इति। क्लीबता अस्ति इति अस्ति, अत्र पश्यन्तु, आम्, यथा तत्र अस्ति सङ्ख्याव्यादे क्लीबतेष्यते। काशिकायां हा, महा क्रियाविशेषणं च क्लीबत्वेष्यते इति अस्ति। काशिकायाम् अन्तिमवाक्यमस्ति, अन्तिमवाक्यम्। अन्यदानं तदेव क्रियाविषयाणां च क्लीबत्वम् इष्यते। एतद् इदानीम् अत्रैव वादः अस्ति वस्तुतः। क्रियाविशेषणानां क्लीबता अपि इष्यते, नपुंसकलिङ्गता अपि इष्यते।
ओ अपि इष्यते इति वा? अस्तु। न न क्रियाविशेषणं च क्लीबता न न न न, अत्रापि नास्ति, परन्तु क्रियाविशेषणानां कर्मत्वम् इष्यते इति दीक्षितः, परन्तु दीक्षितेन तत्र क्लीबता अपि इष्यते इति प्रायः अव्ययत्वं नास्ति, क्लीबता इष्यते इति। अव्ययत्वविचारः अत्र सद्यः नापेक्षितः। क्लीबता, वयं नाम इदानीम् अतिशयं पचति इति यद् उदाहरणं दत्तं, तत्र व्याख्याता किं कथयन् अस्ति, नाम अतिशयशब्दः तत्र नपुंसकलिङ्गे नास्ति, कर्मत्वात् द्वितीया तत्र अस्ति। तर्हि तेन विवरणेन किं ज्ञातं, तेन विवरणेन ज्ञातं क्रियाविशेषणानि हम्म। तत्र नपुंसकलिङ्गे एव भवन्ति इति नास्ति, परन्तु कर्मत्वं तु तेषां भवति, कर्मत्वात् सा द्वितीया तत्र श्रूयते। अन्यथा अतिशयशब्दः भरशब्दः तु सर्वदा पुल्लिङ्गे एव इति व्याख्याता तत्र कथयन् अस्ति। अतः क्रियाविशेषणानां क्लीबता अपि अस्ति इति दीक्षितमतं प्रायः तथा नास्ति इति स्मरामि, तथापि एकवारं द्रष्टव्यः सः विचारः कौमुद्यामपि। अपि च क्रियाविशेषणानां कर्मत्वं नास्ति, कर्तृत्वम् अस्ति इति पुनः नागेशः प्रतिपादयति, तस्यापि अत्र भिन्नम् एकं विस्तरेण व्याख्यानम् अस्ति। परन्तु अस्तु, भवतु, बहुविधविचारः भवितुमर्हति। व्याख्यातुः अनुसारम् अत्र भानुजीदीक्षितः यः अस्ति, तदनुसारं तु इत्थमेतावता अनुभूतं यत् क्रियाविशेषणानां कर्मत्वं भवति, क्लीबता एव भवति इति नास्ति इति, इत्येव खलु। अन्यथा अतिशय किमस्तत्, ऋतु अतिशयं पचति वा? अत्र पश्यन्तु, अतिशयं पचति इति प्रयोगस्तु क्रियाविशेषणत्वात् कर्मत्वेन, ततः पूर्वमुक्तं खलु गाढैकान्ते पुनः तत् प्रमाणानि अपि दत्तवान्। पश्यन्तु, अतिशयभरयोः असत्त्ववचनेऽपि पुंस्त्वमेव इति कथयति, एवं तत्र खलु। अत्र क्रियाविशेषणं पुंलिङ्गे अपि भवितुमर्हति, हा, परन्तु परन्तु अत्र कर्मणि कर्मार्थे द्वितीया अस्ति, कर्मणा द्वितीया तत्र सर्वदा साक्षात् भवति। कथयति अपि, क्लीबता तु न, नियतलिङ्गत्वात्। तर्हि यदि क्रियाविशेषणानां क्लीबता एव इष्टा स्यात् दीक्षितवर्येण, नाम अस्य पित्रापि, तर्हि तु एषः ततः बहिः न गच्छति स्म। अतः अहं यत् स्मरन् अस्मि, क्रियाविशेषणानां कर्मत्वं दीक्षितैः स्वीकृतम्, अपि च अन्- हम्म। कर्मणि द्वितीया तत्र अस्ति। तत् शब्दः मूलतः नपुंसकलिङ्गे वा भवतु, पुल्लिङ्गे वा भवतु, कस्मिंश्चित् वा लिङ्गे वा भवतु, तस्य कर्मत्वं, क्लीबता इति नोक्तं, कर्मत्वम् इति। सुकर्मत्वमस्ति, परन्तु अत्र अन्यः कथयति शीघ्रादीनाम् अनियतलिङ्गानां हि क्रियाविशेषणत्वेन क्लीबता। नाम शीघ्रादयः ये सन्ति, नाम अतिशय भर इति शब्दौ विहाय पूर्वं ये शीघ्रादयः सन्ति ते अनियतलिङ्गाः सन्ति। नाम तदेव सत्त्वार्थे ते विशेष्यानुसारमपि भवन्ति खलु, शीघ्रा जरा, शीघ्रो मृत्युः इत्यादि। क्रियाविशेषणत्वेन विशेषणत्वे ते क्लीबतां प्राप्नुवन्ति। कुतः? यतः तेषां मूलतः असत्त्वधर्मे क्लीबता निर्दिष्टा अस्ति, कोशे निर्दिष्टा अस्ति, तथा अतिशयभरशब्दयोः न निर्दिष्टा अस्ति। अग्रे किं कथयति, न तु नियतलिङ्गानां तथा नास्ति। पश्यन्तु, तदेव अतिशयशब्दः भरशब्दः च नियतलिङ्गः अस्ति। एवं विवेकः करणीयः। हा, काशिकायां यदुक्तं क्रियाविशेषणानां क्लीबता इष्यते, तत्र मतभेदः अस्ति नव्यैः सह इति अहं चिन्तयामि। अत्रत्य विवरणेनापि तथैव ज्ञायमानम् अस्ति इति भाति। एवं खलु। तर्हि अस्तु, अत्र चिन्तनं कुर्वन्तु। इतोपि प्रश्नः यदि महोदय, स्युः। हा, क्षम्यतां। नियतलिङ्गत्वात् इत्यनेन एकमेव लिङ्गं भवति न, तत्र लिङ्गस्य अव्ययम् इति भवति वा नियतलिङ्गत्वात् इति? किं भवति अव्यये? नियतलिङ्गत्वात् इत्यनेन तत्र mm, लिङ्ग एकं तत्र नियतलिङ्गत्वात् इत्युक्ते कः विवक्षा अस्ति महोदय, का विवक्षा अस्ति अत्र? नियतलिङ्गं नाम नित्यं लिङ्गं, तत्र लिङ्गपरिवर्तनं, यथा अतिशयशब्दः भरशब्दः च पुल्लिङ्गे एव भवति, तस्य एव अन्यत् भवति। लिङ्गं न भवति, सत्त्ववाचित्वं वा असत्त्ववाचित्वं वा भवतु इति। अस्तु। तथापि
अतिशयं पचति इत्यत्र अतिशयम् इति अनुस्वारं दृष्ट्वा फलं पत्रं पुष्पं तोयम् इत्यादिवत् नपुंसक नपुंसकलिङ्गं अस्ति। नावगच्छन्तु। ओके ओके, अस्तु अस्तु। क्रियाविशेषणानां कर्मत्वं भवति, अतः तत्र द्वितीया अस्ति। कर्म च पुल्लिङ्गशब्दः अपि भवितुम् अर्हति, नपुंसकलिङ्गशब्दः अपि भवितुम् अर्हति, तावदेव। अस्तु महोदय, स्पष्टमस्ति, धन्यवादः। इति अस्ति। समयः क्षणगतः। महोदय अंतिम प्रश्न महोदय, यदि अतिशय नो चेत भरा शब्द क्वचित स्त्रीलिंग विशेषेण सह प्रयुज्यते तत्रपि महोदय पुल्लिंगवत् वर्तते। हाँ, तत्र तु तथा प्रयोगाः सन्ति वा? महोदय अहं न जानामि, किन्तु मम मनसि नियतलिङ्गम् अस्ति प्रश्न एव खलु। उद्भवति। नियतलिङ्गत्वेन तन्नियतलिङ्गत्वं चेत् तर्हि तु पुल्लिङ्गे एव प्रयोक्तव्यम्। भवती तु अतिशयः जाता, यथा सीतारमायाः मित्रं, सीतारमायाः अपेक्षया अतिशयः इत्येव वक्तव्यं। तत्र नियतलिङ्गानां नियतलिङ्गों के साथ तो छेड़छाड़ नहीं कर सकते ना। अब इत्युक्ते महोदय, यदि विशेष्य स्त्रीलिङ्गे भवति नो चेत् नपुंसकलिङ्गे भवति तत्रपि अतिशय अपि च भरा शब्द पुल्लिङ्गत्वेन एव पुल्लिङ्गे एव वक्तव्यः। वक्तव्यः। अस्तु महोदय। कदाचित् प्रकारान्तरेण स्त्रीत्वं कल्पयितुं शक्यते, यतः अतिशयः अस्याम् अस्ति इति, अतिशया तत्र मतुवर्थे अच् प्रत्ययः कर्तुं शक्यते, परन्तु तावत् कर्तव्यस्य का अपेक्षा, तावत्। सम्यक्, तर्हि अन्ये प्रश्नाः यदि स्युः अग्रिमपाठे चिन्तयामः, अथवा समूहे अपि स्थापयितुं शक्नुमः खलु। ॐ विश्वानि देवसवितर्दुरितानि वरासु वा यद्भद्रं तन्न आसु वा यस्य ज्ञानदया सिन्धोरगाधस्यानघा गुणा सेव्यतामक्षयो धीरा सश्रिये चामृताय च। एवञ्च षड्षष्टितमः पाठः एषः अस्माकं क्रमे स्वर्गवर्गस्य प्रवृत्तः। अग्रिमे पाठे अग्रिमं श्लोकम् अग्रिमं च विषयमादाय उपस्थिताः भविष्यामः। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः शुभदिनं। नमः। नमस्ते महोदय।